शिवाय गुरवे नमः। ॐ नमः शिवाय। वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः, नीलस्तदाङ्गलुब्धश्च शोभनो निरवग्रहः। यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तथा, अमोघार्धः प्रसादश्च अभिगम्यः सुदर्शनः। सिद्धार्थकारी सिद्धार्थः छन्दो व्याकरणोत्तरः, सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः। प्रभावात्मा जगस्तालः तालो लोकहितस्तरुः, सारङ्गो नवचक्राङ्गः केतुमाली सभावनः। भूतालयो भूतपतिर् अहोरात्रमनिन्दितः, वाहिता सर्वभूतानां निलयश्च विभुर्भवः। अमोघः संयतो ह्यस्वो भोजनप्राणधारणः, धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः। गोपालिर्गोपतोर्ग्रामो गोचर्मवसनो हरिः, हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनः। प्रकृष्टारिमहाहर्षो जितकामो जितेन्द्रियः, गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः। महागीतो महामृत्यो ह्यप्सरो गणसेवितः, महाकेतुर्महाधातुर्नैकसानुच्चरश्चलः। आवेदनीय आदेशः सर्वगन्धसुखावहः, तोरणस्तारणो वातः परिधीपतिकेचरः। संयोगो वर्धनो वृद्धो ह्यतिवृद्धो गुणाधिकः, नित्य आत्मा सहायश्च देवासुरपतिः पतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः, आषाढश्च शुषाढश्च ध्रुवो धहरिणो हरः। वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापतः, शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः। अक्षश्च रदयोगी च सर्वयोगी महाबलः, समाम्नायो समाम्नायस्तीर्थदेवो महारथः। निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः, रत्नप्रभूतो रत्नाङ्गो महार्णवनिपानवित्। मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः, आरोहणो अधिरोहश्च शीलधारी महायशाः। सेनाकल्पो महाकल्पो योगो युगकरो हरिः, युगरूपो महारूपो महानागहनो वधः। न्यायनिर्वापणः पादः पण्डितो ह्यचलोपमः, बहुमालो महामालः शशीहरसुलोचनः। विस्तारो लवणः कूपः त्रियुगः सफलोदयः, त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः। बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः, निवेदनः सुखाजातः सुगन्धारो महाधनुः। गन्धपाली च भगवान् उत्तानः सर्वकर्मणाम्, मन्धानो बहुलो वायुः सकलः सर्वलोचनः। तलस्तालः करस्ताली ऊर्ध्वसंहननो महान्, चत्रं सुचत्रो विख्यातो लोकः सर्वश्रयःक्रमः। मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः,
हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्माता शतघ्नीपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजास्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरंहो मनोजवः चन्दने पद्मनाळाग्रः सुरभ्युत्तरणोन्नरः कर्णिकारमहास्रग्वी नीलमौलिः पिनाकधृत् उमापतिरुमाकान्तो जाह्नवीभृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गळः प्रेतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्त्रक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साज्यर्षिर्वसुरादिच्यो विवस्वान् सवितामृतः व्यासः सर्गः सुसङ्क्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः सङ्ख्यासमापनः कलाकाष्ठालवामात्रा मुहूर्ताः क्षपाक्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाज्यः सुनिर्गमः सदा सद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतात्मात्मसम्भवः उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजोऽमरः ईज्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रु राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्दो चिञ्चः सच्चव्रतः शुचिः व्रताधिपः परब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगतः इति श्रीमहाभारते अनुशासनपर्वे श्रीशिवसहस्रनामस्तोत्रं सम्पूर्णम्। ॐ श्रीविश्वनाथाय नमः शिवाय।
श्रीशैलनाथाय नमः शिवाय श्रीचित्सभेशाय नमः शिवाय श्रीवैद्यनाथाय नमः शिवाय। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।